ॐ अथ कीलकम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं जपे विनियोगः। ॐ नमश्चन्द्रिकायै मार्कण्डे उवाच। ॐ विशुद्धगामदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारणे। सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेमं वाप्नोति। सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेमं वाप्नोति। सततं जाप्यतत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तोतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मंत्रो नोधम तत्र न किंचिद विद्यते विना जापेन सिद्धेत विना जापेन सिद्ध न मंत्रो नोधम तत्र न किंचिद विद्यते विना जापेन सिद्धेत। सर्वमुच्चाटनादिकं समग्राण्यपि सिद्धन्ति। लोकसंकामिमामहरः कृत्वा निमन्त्रयामास सर्वमेव विदं शुभम्। स्त्रोत्रं वै चण्डिकायास्तु स्त्रोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः स्त्रोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस तामयथा वन्यन्त्रणां सोऽपि क्षेमं वाप्नोति। सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैसा प्रसीदति ददाति प्रतिगृह्णाति नान्यथैसा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधयानां नित्यं जपत् सस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवापि ततस्तस्य भयं क्वापि हि जायते नाप्रमुत्तु न चैवापि ततस्तस्य भयं क्वापि हि जायते नापमृत्युपत्वं याति न चैवापि ततस्तस्य भयं क्वापि हि जायते नापमृत्युवशं याति। मृतो मोक्षम् अवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वेत न कुर्वाणो विनश्यति ततो ज्ञातव्य सम्पन्नं मिदं प्रारभते बुधैः। सौभाग्यादिच यत्किञ्चित् दृश्यते ललनाजने सौभाग्यादिच यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं। शनैस्तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्रुचिकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तुते सान किं जनैः। ॐ श्रीदेव्या कीलकस्तोत्रं श्रीजगदम्बाय अर्पणमस्तु। श्रीजगदम्बाय नमो नमः श्रीजगदम्बाय नमो नमः श्रीजगदम्बाय नमो नमः।